नमो नमः प्रियछात्राः। अद्य वयम् अष्टमकक्षायाः दीपकम् इत्यस्य पाठ्यपुस्तकस्य प्रथमपरिशिष्टान्तर्गतं विभक्तिप्रकरणम् इति पाठं पठामः। कारकप्रकरणं, विभक्तिप्रकरणं च। क्रियान्वयित्वं कारकत्वम् अर्थात् क्रियया सह यस्य पदस्य शब्दस्य वा साक्षात् सम्बन्धः भवति तत् कारकम् इति उच्यते। संस्कृते षट् कारकाणि भवन्ति। सम्बन्धः सम्बोधनं च कारकेषु न गण्यते यतः तयोः क्रियया सह साक्षात् सम्बन्धः न भवति। कर्तृकारकं प्रथमा विभक्तिः। यः क्रियां करोति सः कर्ता। नियमः स्वतन्त्रः कर्ता। उदाहरणं बालकः गच्छति। वाक्येऽस्मिन् बालकः गमनक्रियां करोति, अतः बालकः इति कर्ता। कर्तरि कारके प्रथमा विभक्तिः भवति। अधुना अहं प्रथमा विभक्तेः तालिकाम् अर्थात् केषाञ्चन शब्दानां प्रथमा विभक्तेः रूपाणि क्रमशः एकवचने, द्विवचने, बहुवचने च वदामि। बालक शब्दः पुल्लिङ्गं, बालकः, बालकौ, बालकाः। बालिका स्त्रीलिङ्गं, बालिका, बालिके, बालिकाः। हरि शब्द पुल्लिङ्गं, हरिः, हरी, हरयः। नदी शब्द स्त्रीलिङ्गं, नदी, नद्यौ, नद्यः। गुरु शब्द पुल्लिङ्गं, गुरुः, गुरू, गुरवः। पितृ शब्द पुल्लिङ्गं, पिता, पितरौ, पितरः। अस्मत् शब्द अहम्, आवां, वयम्। युष्मत् शब्दः त्वं, युवां, यूयम्। कर्मकारकं द्वितीया विभक्तिः। कर्तुः ईप्सिततमं कारकम् अर्थात् कर्ता यत् कारकं सर्वाधिकम् इच्छति तत् कर्मकारकं भवति। नियमः कर्तुरीप्सिततमं कर्म। उदाहरणं छात्रः वेदं पठति। अत्र कर्तुः छात्रस्य ईप्सिततमं वेद इति वर्तते, अतः तत् कर्मकारकम् इति। कर्मणि द्वितीया विभक्तिः भवति। अधुना अहं द्वितीया विभक्तेः तालिकाम् अर्थात् केषाञ्चन शब्दानां द्वितीया विभक्तेः रूपाणि क्रमशः एकवचने, द्विवचने, बहुवचने च वदामि। बालक शब्दः बालकं, बालकौ, बालकान्। बालिका शब्दः बालिकां, बालिके, बालिकाः। हरि शब्दः हरिं, हरी, हरीन्। नदी शब्दः नदीं, नद्यौ, नदीः। गुरु शब्दः गुरुं, गुरू, गुरून्। पितृ शब्दः पितरं, पितरौ, पितॄन्। अस्मत् शब्दः मां, आवां, अस्मान्। युष्मत् शब्दः त्वां, युवां, युष्मान्। करणकारकं तृतीया विभक्तिः। क्रियायाः सिद्धौ यत् सर्वाधिकं सहायकं भवति तत् करणकारकम् इति। नियमः साधकतमं करणम्। उदाहरणं रामः बाणेन रावणं हतवान्। अत्र हननक्रियायाः सिद्धौ सर्वाधिकं सहायकं बाणमस्ति, अतः तत् करणकारकम्। करणे तृतीया विभक्तिः भवति। अधुना अहं तृतीया विभक्तेः तालिकाम् अर्थात् केषाञ्चन शब्दानां तृतीया विभक्तेः रूपाणि क्रमशः एकवचने, द्विवचने, बहुवचने च वदामि। बालक शब्दः बालकेन, बालकाभ्यां, बालकैः। बालिका शब्दः बालिकया, बालिकाभ्यां, बालिकाभिः। हरि शब्दः हरिणा, हरिभ्यां, हरिभिः। नदी शब्दः नद्या, नदीभ्यां, नदीभिः। गुरु शब्दः गुरुणा, गुरुभ्यां, गुरुभिः। पितृ शब्दः पित्रा, पितृभ्यां, पितृभिः। अस्मत् शब्दः मया, आवाभ्यां, अस्माभिः। युष्मत् शब्दः त्वया, युवाभ्यां, युष्माभिः। संप्रदानकारकं चतुर्थी विभक्तिः। यस्मै
किमपि दीयते अथवा यस्य कृते कार्यं क्रियते। नियमः कर्मणायमभिप्रेति स सम्प्रदानम्। उदाहरणं माता बालकाय मोदकं ददाति। अत्र बालकाय इति सम्प्रदानकारकम्। सम्प्रदाने चतुर्थी विभक्तिः भवति। अधुना अहं चतुर्थी विभक्तेः तालिकाम् अर्थात केषाञ्चन शब्दानां चतुर्थी विभक्तेः रूपाणि क्रमशः एकवचने, द्विवचने, बहुवचने च वदामि। बालक शब्दः बालकाय, बालकाभ्यां, बालकेभ्यः। बालिका शब्दः बालिकायै, बालिकाभ्यां, बालिकाभ्यः। हरि शब्दः हरये, हरिभ्यां, हरिभ्यः। नदी शब्दः नद्यै, नदीभ्यां, नदीभ्यः। गुरु शब्दः गुरवे, गुरुभ्यां, गुरुभ्यः। पितृ शब्दः पित्रे, पितृभ्यां, पितृभ्यः। अस्मत् शब्दः मह्यम्, आवाभ्यां, अस्मभ्यं। युष्मत् शब्दः तुभ्यं, युवाभ्यां, युष्मभ्यम्। अपादानकारकम्। पंचमी विभक्तिः यस्मात् पृथक् क्रियते तत् अपादानकारकं भवति। नियमः ध्रुवमपाय अपादानम्। उदाहरणं हिमालयात् गंगा प्रभवति। वाक्यस्मिन् हिमालयात् पृथक् भाव अस्ति, अतः तत् अपादानम्। अपादाने पंचमी विभक्तिः भवति। अधुना अहं पंचमी विभक्तेः तालिकाम् अर्थात केषाञ्चन शब्दानां पंचमी विभक्तेः रूपाणि क्रमशः एकवचने, द्विवचने, बहुवचने च वदामि। बालक शब्दः बालकात्, बालकाभ्यां, बालकेभ्यः। बालिका शब्दः बालिकायाः, बालिकाभ्यां, बालिकाभ्यः। हरि शब्दः हरेः, हरिभ्यां, हरिभ्यः। नदी शब्दः नद्याः, नदीभ्यां, नदीभ्यः। गुरु शब्दः गुरोः, गुरुभ्यां, गुरुभ्यः। पितृ शब्दः पितुः, पितृभ्यां, पितृभ्यः। अस्मत् शब्दः मत्, आवाभ्यां, अस्मत्। युष्मत् शब्दः त्वत्, युवाभ्यां, युष्मत्। अधिकरण कारकम्। सप्तमी विभक्तिः यः क्रियायाः आधारः भवति तत् अधिकरणम्। नियमः आधारो अधिकरणम्। उदाहरणं मुनेः कटे आस्ते। अत्र आधाररूपस्य कटस्य अधिकरणसंज्ञा। अधिकरणे सप्तमी विभक्तिः भवति। अधुना अहं सप्तमी विभक्तेः तालिकाम् अर्थात केषाञ्चन शब्दानां सप्तमी विभक्तेः रूपाणि क्रमशः एकवचने, द्विवचने, बहुवचने च वदामि। बालक शब्दः बालके, बालकयोः, बालकेषु। बालिका शब्दः बालिकायां, बालिकयोः, बालिकासु। हरि शब्दः हरौ, हर्योः, हरिषु। नदी शब्दः नद्यां, नद्योः, नदीषु। गुरु शब्दः गुरौ, गुर्वोः, गुरुषु। पितृ शब्दः पितरि, पित्रोः, पितृषु। अस्मत् शब्दः मयि, आवयोः, अस्मासु। युष्मत् शब्दः त्वयि, युवयोः, युष्मासु। षष्ठी विभक्तिः संबंधः। षष्ठी विभक्तिः अथवा संबंधः यद्यपि कारकेषु न परिगण्यते तथापि वाक्ये तस्य प्रयोगः तु भवति। अतः इदानीम् एतामपि पश्यामः। अधुना अहं षष्ठी विभक्तेः तालिकाम् अर्थात केषाञ्चन शब्दानां षष्ठी विभक्तेः रूपाणि क्रमशः एकवचने, द्विवचने, बहुवचने च वदामि। बालक शब्दः बालकस्य, बालकयोः, बालकानां। बालिका शब्दः बालिकायाः, बालिकयोः, बालिकानां। हरि शब्दः हरेः, हर्योः, हरीणां। नदी शब्दः नद्याः, नद्योः, नदीनां। गुरु शब्दः गुरोः, गुर्वोः, गुरूणां। पितृ शब्दः पितुः, पित्रोः, पितॄणाम्। अस्मत् शब्दः मम, आवयोः, अस्माकं। युष्मत् शब्दः तव, युवयोः, युष्माकं। संबोधनम् एतदपि पश्यामः। संबोधने प्रथमा विभक्तिः एव भवति, अस्य कारकत्वं न भवति। अधुना अहं संबोधनस्य तालिकाम् अर्थात
केषाञ्चन शब्दानां संबोधनस्य रूपाणि क्रमशः एकवचने, द्विवचने, बहुवचने च वदामि। बालक शब्दः हे बालक, हे बालकौ, हे बालकः। बालिका शब्दः हे बालिके, हे बालिके, हे बालिकाः। हरि शब्दः हे हरे, हे हरि, हे हरयः। नदी शब्दः हे नदी, हे नद्यौ, हे नद्यः। गुरु शब्दः हे गुरो, हे गुरु, हे गुरवः। पितृशब्दः हे पितः, हे पितरौ, हे पितरः। अस्मत् युष्मत् शब्दयोः संबोधने रूपाणि न भवन्ति। उपपद विभक्तयः। केचन विशेष नियमाः कारकाणाम् आधारेण विभक्तयः भवन्ति इति वयं ज्ञातवन्तः। किं भवन्तः जानन्ति यत् एतदतिरिच्य अपि बहुत्र केषाञ्चन पदानां योगे सति विभक्तीनां प्रयोगः निर्दिश्यते? न जानन्ति? चिन्ता मास्तु। अहं कानिचन प्रमुखानि उदाहरणानि बोधयामि। नमः स्वस्ति योगे चतुर्थी, यथा देवाय नमः। सह साकं योगे तृतीया, यथा रामेण सह सीता गच्छति। परितः उभयतः योगे द्वितीया, यथा ग्रामं परितः जलमस्ति। प्रियछात्राः, अधुना अहम् एकं श्लोकं वदामि यत्र सर्वेषां कारकाणां नामानि सन्ति। एतद् श्लोकं स्मरणीयम् अस्माभिः। कर्ता कर्म च करणं सम्प्रदानं तथैव च अपादानाधिकरणे इति आहुः कारकाणि षट्। अद्यतनीयं सत्रं भवतां समेषां कृते उपयोगी स्यात् इति उक्त्वा विरमामि। धन्यवादः। नमो नमः। वदतु संस्कृतं, जयतु भारतम्।